ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुति पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लिङ्गानुशासनम् इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे सप्तमः पाठः गतपाठः प्रवृत्तः। अत्र पुल्लिङ्गाधिकारः इति अवान्तरप्रकरणं प्रचलति, तस्य च पञ्चमः पाठः अस्मत्क्रमे प्रवृत्तः। तत्र सर्वादौ अस्माभिः सूत्रं पठितं मरुद्गरुत्तरत्रित्विजः मरुद्गरुत्तरत्रित्विजः इति। एते शब्दाः मर्दादयः पुल्लिङ्गे भवन्ति इति सूत्रस्य अर्थः दृष्टः। ततः ऋषिराशिधृतिग्रन्थिकृमिध्वनिबलिकौलिमौलिरविकविकपिपुनयः मुनयः एते पुल्लिङ्गे भवन्ति शब्दाः इति। एते अयं ऋषिः इति एकम् उदाहरणं दृष्टं, किञ्च प्रकृतिप्रत्ययविभागपरिचयः अपि सर्वस्य शब्दस्य तत्र दृष्टः। तदनन्तरम् अस्माभिः अग्रिमं सूत्रं पठितं ध्वजगजमुञ्जपुञ्जाः ध्वजादयः एते शब्दाः पुल्लिङ्गे भवन्ति इति अस्य अर्थः दृष्टः। ततश्च हस्तकुन्तान्तव्रातवातदूतधूर्तसूतचूतमुहूर्ताः इति अग्रिमं सूत्रं पठितं। हस्तादयः एते शब्दाः पुल्लिङ्गे भवन्ति इति अर्थः दृष्टः। ततः मुहूर्तशब्दस्तु उभयलिङ्गी नाम स्त्रीवर्जलिङ्गे भवति इति अमरकोशे उक्तं वर्तते इति ग्रन्थकारेण उक्तं। ततः सूत्रं पठितं षण्डमण्डकरण्डभरण्डवरण्डतुण्डगण्ड मुण्डपाषण्डशिखण्डाः इति। एते शब्दाः पुल्लिङ्गे भवन्ति इति। अयं षण्डः इत्येवं रीत्या तत्र अर्थः दृष्टः। ततः वंशांशपुरोडाशाः इति सूत्रं पठितं। वंशादयः इति शब्दाः पुल्लिङ्गे भवन्ति। पुरोडाशशब्दविषये उक्तं पुरोदाश्यते पुरोडाशः कर्मणि भञ् भवव्याख्यानयोः प्रकरणे पौरोडाशपुरोडाशातिष्ठन् इति विकारप्रकरणे व्रीहेः पुरोडाशे इति च निपातनात् प्रकृतसूत्रे एव निपातनाद्वा दस्यडत्वं पुरोडाशभुजामिष्टम् इति तत्र पठितं। नाम माघप्रयोगः अपि यः उक्तः सः पठितः। तदनन्तरं तत्र अग्रिमं सूत्रं पठितं ह्रदकन्दकुन्दबुद्बुदशब्दाः इति अग्रिमं सूत्रं पठितम्। अयं ह्रदः इति सूत्रस्य इदम् उदाहरणं दृष्टं। ततः अर्घपथिमत्युर्भुक्षिस्तम्बनितम्बपूगाः इति अग्रिमं सूत्रं पठितम्। अयमर्घः इति अस्य उदाहरणं दृष्टम्। अन्येपि शब्दाः अत्र पुल्लिङ्गे भवन्ति इति सूत्रेण उक्तं। ततश्च पल्लव पल्वल कफरेफकटाः निर्व्यूह मठमणितरङ्गतुरङ्गगन्धस्कन्ध स्कन्ध इति न स्कन्ध मृदङ्गसङ्गसमुद्गपुङ्खाः इति तत्र सूत्रं पठितम्। एते पल्लवादयः शब्दाः पुंसि भवन्ति इति उक्तम्। अयं पल्लवः इत्यादि किञ्च सर्वस्यापि शब्दस्य प्रकृतिप्रत्ययविभागः अपि सामान्येन चर्चितः। ततः सारथ्यतिथिकुक्षिवस्तिपाण्यञ्जलयः इति अग्रिमं सूत्रं पठितम्। एते पुंसि अयं सारथिः इति पठितम् इति पुल्लिङ्गाधिकारः इति च तत्र उक्तं। ततः अग्रिमं सूत्रं अत्रैव च अस्माकं तत्र पुल्लिङ्गाधिकारः सम्पन्नः। अस्य पुल्लिङ्गाधिकारस्य च पञ्चमः एषः पाठः च सम्पन्नः। तदनन्तरं अत्रैव नपुंसकाधिकाराख्यस्य प्रकरणस्य आरम्भः कृतः। तस्य च प्रथमः पाठः अत्रैव आरब्धः। तत्र आदौ नपुंसकम् इति अधिकारसूत्रं पठितम्। अक्षमिन्द्रिये
इति सूत्रं यावत् तस्य अधिकारः भवति, अन्तिमं सूत्रम् अस्मिन् अधिकारे भवति तत् ततः भावे ल्युडन्तः इति अग्रिमं तत्र सूत्रं पठितम्। अस्य अर्थः दृष्टः यत् भावार्थे तत्र लुट् प्रत्ययान्तः यः शब्दः भवति सः नपुंसकलिङ्गे भवति। हसनम् इति प्रयोगः तत्र दृष्टः। ततः भावे किं पचनः अग्निः, इद्मः प्रव्रश्चनः कुठारः, तत्र प्रव्रश्चनः इति प्रयोगः च पठितः। पचनः प्रव्रश्चनः इत्यत्र भावे नास्ति ल्युट् प्रत्ययः, कर्णे कर्णाधिकरणे औष्ठिति कर्णे ल्युट् प्रत्ययः अस्ति इति कृत्वा तस्य नपुंसकलिङ्गता न भवति, अपि तु पुल्लिङ्गतैव भवति इति उक्तं। नाम नोपधः इत्यनेन पुल्लिङ्गता तत्र भवति इति पठितं। ततः अग्रिमं सूत्रं पठितं। निष्ठा च, भावे या निष्ठा तदन्तं क्लीबं स्यात् इति अस्य अर्थः दृष्टः। हसितं गीतम् इति अत्र अर्थः दृष्टः। ततः अग्रिमं सूत्रं पठितं। त्वष्यं तद्धितौ, नाम त्वप्रत्ययः श्यङ् इति च प्रत्ययः यः अस्ति सः तद्धितप्रत्ययः यः अस्ति सः तदन्तशब्दः नपुंसकलिङ्गे भवति। तत्र शुक्लत्वं शौक्ल्यम् इति रूपद्वयं पठितं। ततः श्ञयः षित्वसामर्थ्यात् पक्षे स्त्रीत्वम् इत्युक्तं। चातुर्यं चातुरी, सामग्र्यं सामग्री, औचित्यम् औचिती इति इमानि उदाहरणानि तत्र दृष्टानि। ततः सूत्रं पठितं। कर्मणि च ब्राह्मणादिगुणवचनेभ्यः इति अग्रिमं सूत्रं पठितं। ब्राह्मणस्य कर्म ब्राह्मण्यम् इति अस्य अर्थः दृष्टः, उदाहरणं दृष्टं। तदनन्तरं सूत्रं पठितं। यद्यढग् यगण् उञ्छाश्च भावकर्मणि इति, नाम एते यदादयः प्रत्ययाः अत्र परिगणिताः। एतदन्ताः शब्दाः अपि क्लीबाः भवन्ति, क्लीबलिङ्गस्थाः भवन्ति इति उक्तं। स्तेनाद्यन्नलोपश्च स्तेयं, सख्युर्यः सख्यं सख्यं, नाम यत् प्रत्ययः भवति एतेन स्तेनाद्यन्नलोपश्च इत्यनेन स्तेयम् इत्यत्र। सख्यमित्यनेन सख्यमित्यत्र यः प्रत्ययः भवति। कपिज्ञात्यो ढक् इति ढक् प्रत्ययः अस्ति। कापेयम् इति सिद्ध्यति। पत्यञ्च पुरोहितादिभ्यो यक् इत्यनेन यगन्ततया यक् प्रत्ययान्ततया आधिपत्यमिति सिद्ध्यति। ततः प्राणभृज्याति वयोवचनो गात्रादिभ्यो इत्यनेन अञ् प्रत्ययः सति औष्ट्रमिति सिद्ध्यति। ततः हायनान्तयुवादिभ्यो इत्यनेन अणि सति द्वैहायनमिति सिद्ध्यति। ततः द्वन्द्वमनोज्ञादिभ्यश्च वुञ्, द्वन्द्वमनोज्ञादिभ्यो वुञ् इत्यतः वुञ् इति प्रत्ययः भवति। पिता पुत्रमिति सिद्ध्यति। होत्राभ्यश्चः इत्यनेन च प्रत्ययः सति अच्छावाकीयमिति सिद्ध्यति। ततः अव्ययीभावः इत्यनेन अधिस्त्री इत्यत्र नपुंसकता भवति। तदत्र मध्ये प्रकरणं स्मृतवान् अस्ति ग्रन्थकारः। कुतः इदं स्मृतम् इति द्रष्टव्यं। यतः पाणिनीया खलु एषा व्यवस्था। कदाचित् लिङ्गानुशासनं समग्रमत्र उच्यमानमस्ति इति कृत्वा तदत्र उच्यते। तथा चेत् पाणिनीया समग्रापि लिङ्गव्यवस्था अत्र वक्तव्या खलु, परन्तु तथा सर्वत्र पाणिनीया लिङ्गसम्बद्धा व्यवस्था लिङ्गानुशासनकारेण मूले अपि उक्ता स्यात्। नाम सः पाणिन्याचार्यः एव केषाञ्चन मते, अपरेषां मते तु नास्ति। तथा चेत् सर्वत्र अपि सनपुंसकम् इत्यादि पुरस्सरं पूर्वं पठितां व्यवस्थामपि अत्र वदेत् खलु। अतः एतादृशानि वचनानि दृष्ट्वा अपि ज्ञायते यत् तथा सूत्रकारः एव अत्र रचयिता स्याद्वा इति। भवतु, जातु तत्र भवितुम् अर्हति। कदाचित् अतिरिक्तवचनस्य प्रक्षेपो वा मिश्रणं वा इत्यपि भवितुम् अर्हति, परन्तु तेन प्रयोजनं नास्ति। प्रयोजनम् अस्मादृशानां विषयस्य बोधेन वर्तते इति भावः। इति एतावन्ति सूत्राणि अस्माभिः गते पाठे पठितानि। अयम् अस्मत्क्रमे सप्तमः पाठः लिङ्गानुशासनम् इत्याख्यस्य प्रकरणस्य प्रवृत्तः। किञ्च तत्र पुल्लिङ्गाधिकारस्य अवान्तरः पञ्चमः पाठः, नपुंसकाधिकारस्य च अवान्तरः प्रथमः पाठः अत्र सम्पन्नः अभूत् इति। अधुना अग्रे अस्माकं क्रमे लिङ्गानुशासनप्रकरणस्य अष्टमः पाठः आरब्धः भवति। नपुंसकाधिकारः इत्याख्यस्य अवान्तरप्रकरणस्य च तत्र द्वितीयः पाठः अस्मत्क्रमे अधुना आरब्धः भवति। तत्र
अग्रिमं सूत्रमधुना पठनीयं वर्तते। तत्सूत्रं भवति एवं द्वन्द्वैकत्वम् इति। तत्र द्वन्द्वैकत्वम् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। प्रकृते नपुंसकं लिङ्गम् इत्येतद्द्वयम् अनुवर्तते। समीचीनं। ततः अत्र विग्रहः ज्ञेयः। एकस्य भावः एकत्वं, द्वन्द्वस्य एकत्वं द्वन्द्वैकत्वं। ठीक है, अस्तु। ततः नाम अत्र अर्थः द्रष्टव्यः। द्वन्द्वसमासे यत्र एकत्वं भवति, यद् एकत्वं भवति तत् नपुंसकलिङ्गे भवति। एकत्वं च समाहारे एव भवति द्वन्द्वे इति वयं जानीमः। अन्यथा द्वित्वं वा बहुत्वं वा च भवत्येव इतरेतरयोगद्वन्द्वः यदि वर्तते। अतः उदाहरणं प्रदत्तं पाणिपादं। व्याख्याता किं कथयति तत् पश्यामः। द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इत्यादिना येषां द्वन्द्वानाम् एकवद्भावः भवति ते द्वन्द्वाः नपुंसकत्वाभिधायकाः बोध्याः इत्यर्थः। सम्यक्। समाहारः यत्र विवक्षितः भवति इति। अतः द्वन्द्वैकत्वम् इति तत्र अवगन्तव्यम्। एतेन नाम नपुंसकत्वम् एवम् अवगन्तव्यम्। तर्हि पाणी च पादौ च इति विग्रहः भवति। सम्यक्। तत्र चार्थे द्वन्द्वः इत्यनेन द्वन्द्वसमासः भवति। समासप्रक्रिया सर्वापि अस्माभिः ज्ञायते एव। अतः तत्र प्राण्यङ्गमस्ति इति कारणात् द्वन्द्वश्च प्राणिदूरतेनाङ्गानाम् इत्यनेन एकत्वं भवति। प्रकृतसूत्रद्वारा द्वन्द्वैकत्वम् इत्यनेन तत्र नपुंसकलिङ्गता भवति। अग्रिमं सूत्रमधुना पश्यामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। अभाषायाम् इत्युक्त्वा अभाषायां हेमन्तशिशिरावहोरात्रे च इति भवति सूत्रम्। अभाषायाम् इति सप्तमी विभक्तेः एकवचनान्तं भवति। हेमन्तशिशिरावहोरात्रे इति सप्तमी विभक्तेः एकवचनान्तं भवति। च हेमन्तशिशिरौ इति पृथक् पदमस्ति वा इति सत्यम्। अथवा हेमन्तशिशिर अहोरात्रे नै हेमन्तशिशिरौ इति द्वितीयं पदं भवति। प्रथमाविभक्तेः द्विवचनान्तम्। अहोरात्रे इति तृतीयं पदं भवति। सप्तम्यन्तं च इति अव्ययपदं भवति। तत्र तदेव नपुंसकम् इत्यस्य अधिकारः वर्तते, लिङ्गं तु अनुवर्तते एव। व्याख्याता उक्तवान् स्पष्टं नाम स्पष्टम् इति किमपि वक्तव्यमिति नास्ति। सम्यक्। तर्हि न भाषा अभाषा, तस्याम् अभाषायां हेमन्तश्च शिशिरश्च हेमन्तशिशिरौ। सम्यक् इति अस्ति। अहश्च रात्रिश्च तयोः समाहारः अहोरात्रं तस्मिन् अहोरात्रे। एवमत्र विग्रहः द्रष्टव्यः भवति। तदनन्तरं नाम तत्र सूत्रस्य अर्थः द्रष्टव्यः। नाम वेदे तत्र अभाषायाम्, अभाषा नाम भाषातः लौकिकः विषयः गम्यते। तर्हि अभाषा इति शब्दद्वारा अत्र वेदः एव अवगम्यते। यतः भाषा नाम लोकभाषा, वेदः नाम लोकेतरभाषा इति भावः। तर्हि वेदे हेमन्तशिशिरौ तथा अपि च अहोरात्रे इति द्वयोः शब्दयोः तत्र पूर्वलिङ्गस्य निपातनं क्रियते। नाम एतत् शब्दद्वयं निपात्यते इति भावः। व्याख्याता किं कथयति पश्यामः। इदमपि सूत्रं हेमन्तशिशिरावहोरात्रे च छन्दसि इति सूत्रे छन्दसि इत्युपादानेन गतार्थं नाम तेनैव खलु सिद्धं भवति। अतः अस्य सूत्रस्य अपेक्षा का अग्रे कथयति। हेमन्तशिशिरावित्यत्र तु निर्देशादेव पुंस्तु प्रातिपदिकता बोध्या। नाम प्रातिपदिकम् अत्र पुंस्त्वं भजते इति भावः। तर्हि हेमन्तश्च शिशिरञ्च एवं विग्रहः भवति।
हेमन्त इति शब्दस्य तत्र पुल्लिङ्गता अस्ति एव, अतः हेमन्त शिशिर इत्यनयोः चार्थद्वन्द्वः इत्यनेन समासः यदा भवति तदा पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन शिशिरशब्दस्य लिङ्गं प्राप्तं भवति, परन्तु अत्र हेमन्तशिशिरावहोरात्रे तच्छन्दति इत्यनेन पूर्वशब्दस्य हेमन्तशब्दस्य एव पुल्लिङ्गता भवति। तत्र नाम हेमन्तशिशिरे प्रकृतसूत्रं यदस्माभिः पठ्यमानमस्ति खलु, भाषायां हेमन्तशिशिरावहोरात्रे तच्छन्दति इत्यनेन तत्र पूर्ववत् लिङ्गव्यवस्था भवति। पूर्वं तत्र पुल्लिङ्गे अस्ति, अतः हेमन्तशिशिरौ इति पुल्लिङ्गे एव भवति, परन्तु हेमन्तशिशिरावहोरात्रे तच्छन्दसि इत्यनेनैव गतार्थता भवति इति तु अस्माभिः दृष्टमेव, अतः तदपि बुद्धौ स्थापयेम। अहोरात्रे अहश्च रात्रिश्च खलु, अत्रापि पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति कारणात् नाम तदेव समासान्तप्रत्ययः सर्वोपि अत्र द्रष्टव्यः। अहः सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः, परन्तु लिङ्गनिर्णयः यदा भवति तदा पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन परवत् लिङ्गं प्राप्तं। रात्रिशब्दः तु स्त्रीलिङ्गे भवति, तद्वद् लिङ्गमत्र यद् प्राप्तं भवति तत् प्रकृते न भवति। नाम पूर्वशब्दः यः वर्तते अहन् इति तत्सम्बद्धः एव शब्दः लिङ्गं, तत्सम्बद्धं लिङ्गमेव अत्र समस्तपदस्य भवति इति भावः। एवं खलु। ततः अग्रिमं सूत्रम् अस्मिन् एतावानेव विशेषः भवति। अग्रिमं सूत्रं पठामः। सूत्रं भवति व्याख्याता तु अग्रे गतः स्त्रियाञ्च इति कथयन् अस्ति, ततः पूर्वं सूत्रद्वयमस्ति। अनैङ्कर्मधारयस्तत्पुरुषः इति अधिकारोऽयं नाम अधिकारसूत्रमिदं वर्तते। तत्र अनैङ्कर्मधारयः इति प्रथमाविभक्तेः एकवचनान्तं भवति। तत्पुरुषः इति अपि प्रथमाविभक्तेः एकवचनान्तमेव भवति। सम्यक्। ततः नञ्च कर्मधारयश्च नैङ्कर्मधारयः, न नैङ्कर्मधारयः अनैङ्कर्मधारयः इत्येवं विग्रहः अत्र वक्तव्यः। समीचीनम्, अवगम्यते। ततः कः सूत्रस्य अर्थः नाम तत्र यत् नै नास्ति, यश्च कर्मधारयः नास्ति, तादृशः तत्पुरुषसंज्ञकः समासः यः अस्ति सः नपुंसकलिङ्गस्थः भवति इति उच्यते। इति ततः सूत्रमग्रिमं पठामः। अनल्पे छाया इत्यस्ति। नपुंसकं लिङ्गम् इति अनुवर्तते। कर्मधारयस्तत्पुरुषः इत्यस्य चापि अत्र अधिकारस्य अनुवर्तनमस्ति। तत्र न अल्पम् अनल्पं तस्मिन् अनल्पे सप्तमीविभक्तेः एकवचनान्तम् इत्युक्तमेव। छाया इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तम् अस्ति। ततः अग्रे उदाहरणं पश्यामश्चेत् शरच्छायम् इत्यस्ति। एवं खलु। शराणां छाया इत्यस्ति। षष्ठी तत्पुरुषसमासः अस्ति। न तु अत्र नञ्येव अस्ति, न च कर्मधारे समासः वर्तते इति भावः। नाम नै तत्पुरुषसमासोऽपि नास्ति, कर्मधारे समासोऽपि नास्ति। अतः शराणां छाया शरच्छाया छेच इत्यनेन तुक् भवति। एवं खलु। ततः नपुंसकत्वम् अनल्पे छाया इत्यनेन भवति। ततः नाम ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वत्वविधानं भवति। प्रकृते अनल्प इत्यनेन तत्र बहुत्वं अवगन्तव्यं वस्तुतः इति अस्ति। नाम बहुत्वे विद्यमानः यः छायाशब्दः वर्तते तदन्तात् नैभिन्नात् कर्मधारय भिन्नात् तत्पुरुषसमासात् नैभिन्नात् कर्मधारय भिन्नाच्च तत्पुरुषसमासात् नपुंसकलिङ्गत्वं भवति इति अत्र अर्थः अवगन्तव्यः। छाया नाम अत्र बहूनां शराणां छाया वर्तते। अतः षष्ठी अनल्पत्वमपि अत्र गम्यते। षष्ठी समासः च अत्र भवति। अतः अनल्पे छाया इत्यनेन नपुंसकत्वम् अत्र भवति इति भावः। ततः अग्रिमं सूत्रं पठामः।
राजा मनुष्यपूर्वा सभा इति अस्ति। वस्तुतः गतसूत्रं यत् पठितं तत् छायाबाहुल्ये इत्यनेनैव गतार्थम्। अस्तु अग्रे पठामः। सभा राजा राजा मनुष्यपूर्वा सभा। सभा राजा मनुष्यपूर्वा इति तत्र अष्टाध्याय्याम् अस्ति खलु। अतः तेनैव इदमपि गतार्थतां भजते इति चिन्तयामः। अतः तदपि नाम अत्र इदानीं विचारयामः। राजा अमनुष्यपूर्वा सभा। नैव भेदः अस्ति पश्यामः। राजा अमनुष्यपूर्वा सभा। राजा अमनुष्यपूर्वा इति प्रथमाविभक्तेः एकवचनान्तं भवति। सभा इति प्रथमाविभक्तेः एकवचनान्तं च भवति। राजा च अमनुष्यश्च राजा मनुष्यौ तौ पूर्वौ यस्याः सा राजा मनुष्यपूर्वा। एवं द्वन्द्वगर्भः इतरेतरयोगद्वन्द्वगर्भः बहुव्रीहिः अत्र भवति। ततः नपुंसकं लिङ्गम् इत्यनयोः द्वयोः अत्र अधिकारो भवति। तदनन्तरम् अकर्मधारेस्तत्पुरुषः इति च अधिकारः अत्र सम्पद्यते। कः अर्थः सूत्रस्य इति चेत् राजपर्यायः अपि च अमनुष्यपर्यायः यः शब्दः वर्तते सः शब्दः क्वचित् समस्तपदे पूर्वपदत्वेन यदि भवति, उत्तरपदत्वेन च यदि तत्र सभाशब्दः भवति तदा तदन्तस्य नैभिन्नस्य कर्मधारे भिन्नस्य तत्पुरुषसमासस्य च नपुंसकलिङ्गता भवति इति अस्य सूत्रस्य अर्थः भवति। उदाहरणेन इतोपि विषयः अत्र स्फुटो भविष्यति। तत्र इनसभम् इत्यादि इति नाम इनस्य सभा इत्युच्यते। राज्ञाम् अथवा स्वामिनां सभा इनसभा इति। अत्र षष्ठीतत्पुरुषसमासः वर्तते। नाम अत्र अनैकर्मधारे तत्पुरुषः अयं समासः वर्तते। अतः तत्र इनसभम् इत्यत्र इनस्य सभा इत्युच्यते। राजामनुष्यपूर्वा सभा इत्यनेन सूत्रेण नपुंसकलिङ्गत्वं विधीयते। ततः ह्रस्वनपुंसकप्रातिपदिकस्य इत्यनेन ह्रस्वः विधीयते। इनसभम् इति प्रयोगः सिद्धः भवति इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अधुना अग्रिमं सूत्रं पठामः। इनसभम् इनस्य सभा तत्र इन्द्रविशेषार्थे इन इति प्रयुज्यते। तर्हि तत्र नञ्समासोऽपि नास्ति, कर्मधारयोऽपि नास्ति, षष्ठी तत्पुरुषः अस्ति। अतः सभा मनुष्यपूर्वा राजा मनुष्यपूर्वा सभा इत्यनेन नपुंसकलिङ्गता भवति। ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन नपुंसकत्वं च प्रकृतेशब्दस्य भवति इति अस्ति। अग्रिमं सूत्रम् अधुना पश्यामः। तत्र मूले सूत्रं दृश्यते। सुरासेनाच्छायाशाला निशास्त्रियाञ्च। तत्र सुरासेनाच्छायाशाला निशाः इति प्रथमाविभक्तेः बहुवचनान्तं भवति। इतरेतरयोगद्वन्द्वः अत्र भवति। स्त्रियाम् इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। तत्र सुरा च सेना च शाला च छाया च शाला च निशा च एते शब्दाः अत्र भवन्ति। ततः व्याख्याता किं कथयति? स्त्रियां चेति मूले उक्तं खलु। अस्य सूत्रस्य एव एकदेशः उक्तः वर्तते। चेन नपुंसकमित्यर्थः। नाम चकारग्रहणेन प्रकृते नपुंसकलिङ्गमपि भवति इति भावः। तत्र उदाहरणानि यथा यवसुरा यवसुरं यवानां सुरा इति विग्रहे सति उभयथापि भवति। ब्राह्मणानां सेना ब्राह्मणसेना ब्राह्मणसेनं, वृक्षस्य छाया वृक्षच्छाया वृक्षच्छायं, गवां शाला गोशाला गोशालं, रौद्री चासौ निशा च रौद्रनिशा
रौद्रनिशं परन्तु अनैकर्मधारयस्तत्पुरुषः। अतः निशाशब्दस्य तु उदाहरणान्तरमेव अत्र द्रष्टव्यं, यद्यपि अत्र उदाहरणानि न दत्तानि, अस्माभिः स्वयं द्रष्टव्यानि एवं खलु। राक्षसानां निशा इति वा वक्तुं शक्यते। राक्षसनिशा खलु। अतः रौद्री चासु निशा इति तु न भवितुमर्हति। यदा अनैकर्मधारयस्तत्पुरुषः इत्यस्य अनुवर्तनम् अत्रापि स्यादेव इति भाति, अथवा नास्ति वा इति, गतसूत्रद्वये एव आसीत् वा इति द्रष्टव्यं। तादृशी सूचना एतावता नास्ति, पश्यामः। तदनन्तरम् अग्रिमं सूत्रं पठामः। व्याख्याता किं कथयति? गतसूत्रविषये कथयति किं? विभाषासेना इति विभाषापदोपादानेन इदं गतार्थं। विभाषासेनासुराच्छायाशालानिशानां, तत्र विभाषा इति पदस्य उपादानं ग्रहणं कृतं वर्तते, तेन इदमपि सूत्रं गतार्थं भवति। नाम तेनैव अत्र लिङ्गनिर्णयः भवति, एतदपेक्षितमिति नास्ति। एवं खलु। अग्रे सूत्रमुच्यते। मम सविधे पुस्तकं यदस्ति तत्र सूत्रं दृश्यते परवत्। पाठान्तरमत्र पश्यामश्चेत् सूत्रमिदं शिष्टं परवत् इत्येवं रीत्यापि दृश्यते। तत्र शिष्टम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। परवत् इति अव्ययं भवति। परेण तुल्यं परवत्। लिङ्गं तत्पुरुषः इति अनुवर्तते। इतः पूर्वं तर्हि अनैकर्मधारयस्तत्पुरुषः इत्यस्य अधिकारः अवगन्तव्यः। अधुना तु तावत् अस्य ग्रहणसामर्थ्यात् अन्यस्तत्पुरुषः परवल्लिङ्गः स्यात् इति अर्थः आयाति। एवं खलु। तत्र रात्रान्हाः पुंसि इति पूर्वं पठिता व्यवस्था अत्र स्मर्यमाणा अस्ति, परन्तु व्याख्याता शिष्टं पर्वत् इत्यत्र किं कथयन्नस्ति इति पश्यामः। तत्र परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रोपात्तः इत्यर्थः। पर्वदिति सूत्रस्य स्मारकमिह पर्वदिति न त्विदम् अपूर्वम् इति। पर्वल्लिङ्गं द्वन्द्वतत्पुरुषस्य इत्यस्य स्मारकमिदं वर्तते। अपूर्वविधिः एषः नास्ति। तत्पुरुष इति द्वन्द्वस्याप्युपलक्षणम्। तत्पुरुष इति समासः सः खलु। अतः द्वन्द्वस्यापि अत्र उपलक्षणभूतः भवति सः इत्युच्यते। द्वन्द्वस्यापि अत्रैव निर्णयः भवति इति भावः। द्वन्द्वे अपि पर्वत् लिङ्गम् अवगन्तव्यम् इति भावः। सम्यक्। तर्हि अर्धपिप्पली इति उदाहरणं प्रसिद्धं पठितं खलु अस्माभिः। अर्धपिप्पली, तर्हि अत्र तत्पुरुषः अस्ति एव, अतः पिप्पली इत्यस्य एव लिङ्गं समस्तशब्दस्य अत्र भवति। रात्रान्हाः पुंसि इति पूर्वं पठितं सूत्रं स्मारयन्नस्ति। अत्र तदेव रात्रशब्दान्तः अहंशब्दान्तश्च यः शब्दः सः पुल्लिङ्गे भवति। अहोरात्रः, रात्रेः पूर्वभागः पूर्वरात्रः, पूर्वाह्णः, द्व्यह्नः इत्येवमत्र उदाहरणानि अस्माभिः पूर्वं सुष्ठु पठितान्येव। अहश्च रात्रिश्च अनयोः समाहारे अहोरात्रशब्दः तच्चार्थे द्वन्द्वः इत्यनेन द्वन्द्वसमासः भवति। अहः सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रः इत्यनेन समासान्तः अचिति प्रत्ययः भवति। सर्वमपि इदं पूर्वं पठितमस्ति। एवं खलु। तानि उदाहरणानि अस्य सूत्रस्य सर्वाणि पूर्वं पठितानि सन्ति। विशेषेण नूतनतया अत्र किमपि वक्तव्यमिति नास्ति। एवं किल। ततः अग्रे सूत्रं भवति अपथपुण्याहे नपुंसके इत्यस्ति।
कः अस्य अर्थः? आदौ अत्र विग्रहं पश्यामः। अपथञ्च पुण्याहञ्च, अनयोः इतरेतरयोगद्वन्द्वः भवति। अपथपुण्याहे नपुंसके इति सप्तमीविभक्तेः एकवचनान्तं भवति। अपथशब्दः पुण्याः शब्दश्च नपुंसकलिङ्गे भवति इति सूत्रस्य अर्थः तावदेव। अपथं नपन्थाः इति विग्रहः भवति। रिपूरब्धूः पथामानक्षित्यनेन समासान्तः अप्रत्ययश्च अत्र भवति। ततश्च पुण्याः इति शब्दस्यापि अत्र पुण्यस्विनाभ्याम् अन्नः क्लीबतेष्टा इत्यनेन क्लीबलिङ्गता भवति इत्यपि अवगन्तव्यं। समीचीनं। ततः तत्र तदेव रात्राह्नाः पुंसि च इत्यनेन प्राप्तायाः क्लीब पुंस्त्वस्य प्राप्तस्य पुंस्त्वस्य अपवादः अत्र अयं भवति इति अवगन्तव्यं। सम्यक्। पुण्यञ्च तद् अहञ्च, पुण्याहम् इत्यत्र एवं विग्रहः अवगन्तव्यः। पुण्यञ्च तद् अहः च एवं विग्रहः अवगन्तव्यः भवति। विशेषणं विशेषेण बहुलमित्यनेन समासः भवति। राजाहस्सकिभ्यष्टच इति टच् प्रत्ययः भवति। आह्नष्टखोरे इत्यनेन टिलोपः भवति। पुण्य अह अ सवर्णदीर्घः भवति। पुण्याः रात्राह्नाः पुंसि इत्यनेन अत्रापि पुंलिङ्गता प्राप्ता भवति। तत्प्रबाध्य अपथपुण्याहे नपुंसके इत्यनेन नपुंसकता च अत्र विधीयते इति। सम्यक्। ततः अग्रिमं सूत्रम् अधुना पठामः। व्याख्यायां मूले च अग्रिमं सूत्रं दृश्यते। संख्या पूर्वा रात्रिः इति इत्यस्ति। व्याख्याता कथयति संख्यापूर्वं रात्रं क्लीबम् इत्यस्य अनुवादः इति कथयति इति अस्ति खलु। तद् वार्तिकमस्माभिः पूर्वं पठितं वर्तते एव। संख्यापूर्वा यस्मिन् अथवा यस्य अथवा यस्याः सा संख्यापूर्वा का सा रात्रिः क्लीबलिङ्गे भवति। तत्पुरुषः नपुंसकम् इत्येतद्द्वयमत्र अनुवर्तते। संख्यापूर्वं वर्तते यस्मात् रात्रिशब्दात् तादृशान्तः रात्रिशब्दः नपुंसकलिङ्गे भवति। सम्यक्। द्विरात्रम् इति साध्यते। द्वयोः रात्र्योः समाहारः इति विग्रहे तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासे सर्वैकदेशसङ्ख्यातपुण्याच रात्रिः इत्यनेन समासान्तटच् प्रत्यये यस्य इति च इत्यनेन इकारस्य लोपे सति द्विरात्रशब्दः सिद्धः भवति। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन स्त्रीत्वं प्राप्तं, परन्तु रात्राह्नाः पुंसि च इत्यनेन च नैव आम् इत्यनेन पुल्लिङ्गता प्राप्ता। नाम परवल्लिङ्गं तत्पुरुषयोः इति प्रबाध्य रात्राह्नाः पुंसि इत्यनेन पुंस्त्वं प्राप्तं। पुनः तस्यापि बाधः प्रकृतसूत्रेण संख्यापूर्वरात्रिः इत्यनेन क्रियते चेत् त्रिरात्रम् इति सिद्ध्यति। द्विरात्रं त्रिरात्रं मूले त्रिरात्रमिति एकमेव दृश्यते खलु। त्रिरात्रमपि एवमेव। ततश्च प्रत्युदाहरणम् उपस्थाप्यते। किं संख्यापूर्वेति किं सर्वरात्रः। प्रकृते रात्रि इति शब्दात् पूर्वं संख्यावाचकः शब्दः नास्ति, सर्व इति शब्दः वर्तते। अतः सर्वरात्रः इति अत्र सिद्धः भवति अयं शब्दः इति। अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। द्विगुः स्त्रियाञ्च इति। द्विगुः इति प्रथमाविभक्तेः एकवचनं, स्त्रियाम् इति सप्तमीविभक्तेः एकवचनं, च इति अव्ययपदं भवति। नपुंसकं लिङ्गम् इति अनुवर्तते। अपि च तत्पुरुषः इत्यस्य चापि अत्र अनुवर्तनं भवति। अनैकर्मधारेस्तत्पुरुषः इत्यतः। ततश्च कः अर्थः इति चेत् नाम द्विगुसंज्ञकः यः शब्दः भवति, द्विगु नाम समासः तत्र अवगन्तव्यः भवति।
ते नपुंसक नाम ते स्त्रियाञ्च नाम स्त्रीलिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति, स्त्रीलिङ्गे अपि भवन्ति प्रयोगम् अवलम्ब्य। तत्र भवन्तः सर्वमपि स्मरन्तः स्युः। अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इति एवं पात्राद्यन्तत्वान्न इति च तदेव अत्र वर्तते। व्याख्याता कथयति चान् नपुंसकमिति सम्बध्यते। इदमपि अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः पात्राद्यन्तस्य न इत्यनेन गतार्थम् अत एव आह व्यवस्थयेति मूले उक्तं खलु, व्यवस्थया सम्यक् इत्यस्ति। ततः उदाहरणं पञ्चमूली इति अस्ति खलु। तर्हि तत्र अस्य विग्रहं पश्यामश्चेत् पञ्चानां मूलानां समाहारः इति भवति। तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासः न लोपः प्रातिपदिकान्तस्य इत्यनेन पञ्चनित्यस्य न लोपः भवति। पञ्चमूला स नपुंसकमित्यनेन नपुंसकलिङ्गता प्राप्ता आसीत्, परन्तु प्रकृते द्विगुः स्त्रियाञ्च इत्यनेन स्त्रीलिङ्गता भवति। वार्तिकद्वारा चेत् तर्हि तु तत्र अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः तेनैव इदं सिद्धं भवति। अपि च त्रिलोकी इत्यत्रापि एषा एव व्यवस्था अस्माभिः अवगन्तव्या भवति। त्रिभुवनं तर्हि तत्र त्रयाणां भुवनानां समाहारः त्रिभुवनी इति न भवति। अतः यथोद्देशं यथा तत्र यथा लक्ष्यं तत्र निर्णयः लिङ्गनिर्णयः अथवा प्रकृतसूत्रेण तत्र लिङ्गव्यवस्था अवगन्तव्या। सम्यक् अग्रिमं सूत्रं पठामः। इसुसन्तः इति अस्ति। इसुसन्तः इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। इश्च उश्च इसुसौ, इसुसौ अन्ते यस्य सः इसुसन्तः एवं खलु। नपुंसकं लिङ्गम् इति एतच्च प्रकृते अनुवर्तते। अतः अत्र सूत्रस्य अर्थः सरलः एव। इस् प्रत्ययः यस्य अन्ते भवति अथवा इस् यस्य अन्ते भवति, उस् यस्य अन्ते भवति, तादृशः शब्दः नपुंसकलिङ्गे भवति। हविः धनुः हुदानादनयोः इति सूत्रात् अर्चि शुचि हृसृ इत्यादि सूत्रद्वारा इसि प्रत्ययः भवति, तस्य इस् इति अवशिष्यते। एवमेव धनधान्ये इति तत्र धातोः अर्तिपृ इत्यादि उणादिसूत्रात् उस् प्रत्ययः इति धनुस् इति शब्दः सिद्धः भवति। उभयोः अपि इसुसन्तः इत्यनेन सूत्रेण नपुंसकलिङ्गता विधीयते। हविः हविषि हवींषि, धनुः धनुषि धनूंषि एवं प्रयोगाः भवन्ति। सम्यक् व्याख्याता किं कथयति? अर्चिशुचि हृसृपि छर्दिभ्य इसिः जने रुसिः एतयोः उपात्तौ एतौ। अत्र उणादिषु एतौ पठितौ वर्तेते इति भावः। अग्रिमं सूत्रं पठामः। अर्चिस्त्रियाञ्च व्याख्याता अत्र न किमपि कथयति। तत्र अर्चिः इति प्रथमा विभक्तेः एकवचनान्तं पदं भवति। स्त्रियाम् इति सप्तम्यन्तं भवति। च इति अव्ययपदं भवति। नपुंसकं लिङ्गम् इति एतद्वयम् अत्र अनुवर्तते। तत्र सूत्रस्य अर्थः कः इति चेत् इसन्तत्वेपि अर्चिः स्त्रियां नपुंसके च स्यात्। इयम् इदं वा अर्चिः, इयम् अर्चिः इदमर्चिः इति उभयथापि प्रयोक्तुं शक्यते। अर्चधातोः अर्चि शुचि इत्यादि सूत्रद्वारा इसि प्रत्यये सति अर्चिस् इति शब्दः सिद्धः भवति खलु। तर्हि नाम नपुंसकलिङ्गे चेत् अर्चिः अर्चिषि अर्चींषि, स्त्रीलिङ्गे चेत् अर्चिः अर्चिसौ अर्चिसः इति किमपि रूपम् अवगन्तव्यम्। सम्यक् अग्रिमं सूत्रं व्याख्याता अपि कथयन् अस्ति। छर्दिस्त्रियामेव
मूले छदिः छर्दि इति नास्ति, छदिः इति अस्ति। तत्र रेफः परिष्करणीयः, पाठभेदेषु अपि छदिः इत्येव दृश्यमानं वर्तते। तर्हि अस्य पदपरिचयं यदि वयं प्राप्नुमः तर्हि छदिः इति प्रथमाविभक्तेः एकवचनं भवति, स्त्रियाम् इति सप्तमी विभक्तेः एकवचनं भवति, एव इति अव्ययपदं च अत्र भवति। सम्यक्। ततः प्रयोगः द्रष्टव्यः। किमस्ति? इयं छर्दिः। ओह्, पाठभेदः अस्ति वा? तर्हि तु मूले तु धैर्येण कथयति कः। उदाहरणे मम पुस्तके मूले उदाहरणे अपि इयं छर्दिः इति कथयति। अग्रे च किं कथयति? तत्र छद्यते अनेन इति छादेश्चुरादिणन्तात् अर्चिशुचि इत्यादिना इस् क्व छदिः। तर्हि तु छर्दिः इति न स्यात्, छदिः इत्येव स्यात्। रेफः कुतः आगतः? इस्मन् इत्यादिना ह्रस्वः। पटलं छदिरित्यमरः। तत्र पटलसाहचर्यात् साहमर्यात् इति जातमस्ति, साहचर्यात् इति वक्तव्यम्। एवं खलु इति अस्ति। तत्र पटलसाहचर्यात् छदिशः क्लीबतान् वदन्तः अमरव्याख्यातारः उपेक्ष्याः। एवं खलु? तथा न भवति। ते उपेक्ष्याः, ते न किमपि जानन्ति। अथवा प्रयोगः द्रष्टव्यः। किमपि न जानन्ति नाम इति दीक्षितः कथयति नाम उपेक्षयाः। तेषाम् उपेक्षा एव कर्तव्या इति भावः। एवं खलु? व्याख्याता अत्र किं कथयति? यद्यपि छदिः इत्यस्य इसन्तत्वेन नपुंसके प्राप्ते विशेषोपादानेन स्त्रियामित्यनेन एव स्त्रीत्वलाभे सिद्धे एवकारः व्यर्थः क्व सूत्रे। तथापि पटलं छदिः इति अमरग्रन्थप्रदर्शनेन साहचर्यात् नपुंसकत्वमपि इति भ्रान्तिः स्यात्, तन्निवारणाय एवकारः। तथा कथं वक्तुं शक्यते? भोः, व्याख्याता भ्रान्तः इति अहं चिन्तयामि। तदा शक्यते यदि पाणिनिः अमरात् परतः अथवा अनन्तरं जातः स्यात्, परन्तु तथा तु न भवति। पाणिनिः तु अमरात् प्राक्तनः इत्येव अस्ति खलु इति अत्र इदमपि चिन्तनं कर्तव्यम्। तर्हि अर्चिः स्त्रियां च नाम क्षन्तव्यं, छदिः स्त्रियामेव नाम स्त्रीलिङ्गे एव अयं छदिति शब्दः भवति इति भावः। इति प्रत्ययान्तः अर्चिषुचि इत्यादिना इति प्रत्ययः भवति इति। अत्र वस्तुतः मूलतः छद अपवारण इति धातुः भवति, ण्यन्तः छादि इति। सा सर्वापि प्रक्रिया मूले उक्ता एव अस्ति। अस्माभिः च तादृशी प्रक्रिया असकृत एतावता विचारिता वर्तते। अतः क्लेशाय यः कोऽपि विषयः अत्र नास्ति। अग्रे व्याख्याता अग्रे पुनः कथयति, अत एव वक्ष्यति अमरव्याख्यातार इति। अस्येति कुतः आयातं? मुखनयन इति सूत्रस्य। अस्तु तत् अग्रे अस्ति, पश्यामः। तत्र अग्रिमं सूत्रम् अधुना पठामः। सूत्रं भवति मुखनयनलोहवनमांसरुधिरकार्मुकविवरजलहलधनान्नाभिधानानि। सम्यक्। तत्र सूत्रे एकमेव पदं भवति, विग्रहः द्रष्टव्यः। मुखञ्च नयनञ्च लोहञ्च वनञ्च मांसञ्च रुधिरञ्च कार्मुकञ्च विवरञ्च जलञ्च हलञ्च धनञ्च अन्नञ्च। मुखनयनलोहवनमांसरुधिरकार्मुकविवरजलहलधनान्नानि तेषाम् अभिधानानि मुखनयनलोहवनमांसरुधिरकार्मुकविवरजलहलधनान्नाभिधानानि। एवम् इतरेतरयोगद्वन्द्वगर्भ षष्ठीतत्पुरुषः अत्र भवति। सम्यक्। नपुंसकं लिङ्गम् इति चानुवर्तते। कः सूत्रार्थः? मूले द्रष्टव्यम्। एतेषाम् अभिधायकानि क्लीबे स्युः। नाम
मुखादिशब्दानाम् अभिधायक वाचकाः ये शब्दाः वर्तन्ते इति वक्तव्यं। ते नपुंसकलिङ्गे भवन्ति इति भावः। एकैकं पश्यामः मुखमाननम् इत्यस्ति। तत्र आनन इति शब्दः भवति। मुखशब्दः मुख इति खनु अवधारणे इति धातोः डित् नखे डित् खनेर् मुट् च उदात्तः इत्यनेन अच् प्रत्यये सति धातोः मुडागमे च सति मुखशब्दः सिद्धः भवति। ततः आनन इति तत्र आङ् पूर्वकात् अनप्राणन इति धातोः जुटि सति आननशब्दः सिद्धः भवति। एवमेव नयन इति णीयप्रापण इति धातोः करणाधिकरणयोश्चित्यनेन जुट् प्रत्यये सति सिद्धः भवति। अपि च लोचन इति लोचदर्शन इति धातोः जुडन्तः सिद्धः भवति। अग्रे मूले उक्तं लोहं कालम् एवं खलु। लूयछेदन इति धातोः बाहुलकात् ह प्रत्यये सति लोहशब्दः सिद्धः भवति। ततश्च काल इति संस्थ्यानयोः इत्यस्मात् घञ् प्रत्यये अस्ति कालशब्दः सिद्धः भवति। ततश्च वनङ्गहनमिति दत्तं खलु। तत्र वनसम्भक्तौ इत्यतः तत्र पचाद्यचि सति वनशब्दः सिद्धः भवति। ततश्च गहन इति गाहु विलोडने इति धातोः बहुलमन्यत्रापि इत्यनेन युच् प्रत्यये सति कृच्छ्रगहनयोः इति सूत्रस्य निर्देशद्वारा धातोः ह्रस्वत्वे सति गहनशब्दः सिद्धः भवति। तथा मांसमामिषम् इत्युक्तं मनज्ञान इति धातोः मनेर्दीर्घश्च इति सूत्रद्वारा सप्रत्यये सति तत्र मनेर्दीर्घश्च तेन दीर्घोऽपि भवति मांस इति शब्दः सिद्धः भवति। आमिष इत्यत्र आङ् पूर्वकात् मिषस्पर्धायाम् इति धातोः इगुपतज्ञाप्रीकिरः इति सूत्रद्वारा कप्रत्यये सति आमिषशब्दः सिद्धः भवति। ततः रुधिरं रक्तमिति उक्तं मूले रुधिर इति धातोः इषिमदिमुदि इति उणादिसूत्रद्वारा किरच प्रत्यये सति रुधिरशब्दः सिद्धः भवति। रक्त इति तु रञ्जरागे इति धातोः क्तप्रत्यये सति रक्तशब्दः सिद्धः भवति। ततः कार्मुकं शरासनम् इति अग्रे उक्तं मूले तत्र कर्मन् इति शब्दात् ऊकै प्रत्ययः भवति। तस्मात् कार्मुक इति शब्दः सिद्धः भवति। किञ्च शरासनं शराणाम् आसनम् इति विग्रहे सति विग्रहे सति अथवा शराः अस्यन्ते क्षिप्यन्ते अनेन इति शर उपपदे असुक्षेपणे धातोः हलश्च इत्यनेन घञ् प्रत्यये सति शरासनशब्दः सिद्धः भवति। ततः विवरं बिलं तत्र विपूर्वकात् वृञवर्णे इति धातोः पचाद्यचि विवरशब्दः सिद्धः भवति। बिल इत्यत्र बिलभेदने इति धातोः इहुवदज्ञापरीकृः इत्यनेन प्रत्यये सति बिलशब्दः सिद्धः भवति। ततः जलं वारि तत्र जल अवधारणे इति धातोः पचाद्यचि जलशब्दः सिद्धः भवति। व्रियवर्णे इति धातोः तत्र वसिवपि इति उणादिसूत्रद्वारा ईं प्रत्यये सति वारिशब्दः सिद्धः भवति। ततः हलं लाङ्गलम् इति अग्रे उक्तं मूले हलशब्दः तत्र हल विलेखने धातोः पचाद्यचि सिद्धः भवति। लाङ्गल इति लघिगतौ इति धातोः करच् प्रत्यये सति लाङ्गलशब्दः सिद्धः भवति। धनं द्रविणं तत्र धनशब्दविषये पश्यामश्चेत् धनधान्य इति धातोः पचाद्यचि धनशब्दः सिद्धः भवति। ततश्च द्रुगतौ इति धातोः द्रुदक्षिभ्यामिनन् इत्यनेन इनन् प्रत्यये सति द्रविणशब्दः सिद्धः भवति। ततः मूले उक्तम् अन्नमशनम् अधभक्षण इति धातोः क्तप्रत्यये सति हृदाभ्यां निष्ठात् इत्यादि सूत्रद्वारा नत्वे सति अन्न इति शब्दः सिद्धः भवति। ततः अशभोजन इति धातोः ल्युट् प्रत्यये सति अशन इति शब्दः सिद्धः भवति इति अन्नशब्दः एव सूत्रे अन्तिमः पठितः। अपि च
एते एतावन्तः शब्दाः अत्र प्रकृतसूत्रद्वारा मुखनयन लोह इत्यादि सूत्रद्वारा नपुंसकलिङ्गाः भवन्ति इति अस्य सूत्रस्य विशेषः भवति। समीचीनं। ततः अग्रे कथयति अस्यापवादानाः त्रिसूत्र्या व्याख्याता कथयति अस्येति अस्य नाम मुखनयन इति सूत्रस्य अधुनैव यत् सुदीर्घं सूत्रं पठितं तस्य सूत्रस्य इदानीम् अपवादसूत्राणि अग्रे उच्यमानानि सन्ति इति भावः। नाम त्रीणि अपवादसूत्राणि अग्रे उच्यन्ते इति भावः। तत्र आद्यं भवति सीरार्थौदनाः पुंसि व्याख्याता इङ्गितं करोति सीरार्थौदनाः सम्यक्। अग्रे च कथयति सीरशब्दः हलाभिधानः अर्थशब्दस्तु धनशब्दस्य पर्यायः ओदनशब्दः अन्नवाची भिस्सा भिस्सा भिस्सटा शब्दौ तु दग्धान्नपरा परौ इति तयोः स्त्रीत्वे नक्षतिरिति नक्षतिः इति सम्यक् इति अस्ति। तर्हि आम् अत्र सामान्येन प्रकृतिप्रत्ययविभागमपि चर्चामः। सीर् इत्यत्र शीबन्धने धातोः शुसि चिमीनां दीर्घश्च इत्यनेन क्रन् इति प्रत्ययः भवति। ततः क्रन् इत्येतस्य च र इति अवशिष्यते। अतः सीर इति शब्दः सिद्धः भवति। दीर्घश्चापि अत्र भवति इत्यपि अवगन्तव्यम्। ततः सीरार्थौदनाः भवति। अर्थ इति शब्दः अपि पठितः खलु। अर्थ उपयाञ्चायाम् इति धातोः अकर्तृजकारके संज्ञायाम् इत्यनेन सूत्रेण घञ् प्रत्ययसति अर्थशब्दः सिद्धः भवति। सम्यक्। ओदन इत्यत्र उन्दीक्लेदन इति धातोः उन्देर्नलोपश्चित्तेन युच् प्रत्ययसति ओदनशब्दः सिद्धः भवति। सर्वेषां प्रकृते गतसूत्रेण नपुंसकलिङ्गता प्राप्ता, परन्तु एतेन पुल्लिङ्गता विधीयते इति भावः। सम्यक्। अग्रिमं सूत्रमत्र पठामः। वक्त्रनेत्रारण्यगाण्डीवानि पुंसि च इत्युच्यते। तत्र वक्त्रनेत्रारण्यगाण्डीवानि इति प्रथमाविभक्तेः बहुवचनान्तमिदं पदं भवति। ततश्च पुंसि इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। च इति तु अव्ययपदं भवति। ततः वक्त्रो वक्त्रं नेत्रो नेत्रम् अरण्यो अरण्यं गाण्डीवो गाण्डीवम् एवम् उभयलिङ्गित्वं च अत्र भवति। सम्यक्। वचपरिभाषणे इति धातोः गृधि वीपचि वचि इत्यादि सूत्रद्वारा अत्र प्रत्ययसति वक्तृ इति शब्दः सिद्धः भवति। नेत्र इत्यत्र णीयप्रापणे इति धातोः ष्टर्न् प्रत्ययसति दाम्निषसु युयुजस्तु तुद् इत्यादि अष्टाध्यायीसूत्रद्वारा ष्टर्न् प्रत्ययसति नेत्र इति शब्दः सिद्धः भवति। ततः अरण्य इति अस्ति खलु अग्रे ऋगतौ इति धातोः अर्तेर्निच्च इति सूत्रद्वारा अन्यप्रत्ययः सति। कः प्रत्ययः? अन्य इति प्रत्ययः। धातोः गुणः भवति। अरण्य इति शब्दः सिद्धः भवति। ततश्च गाण्डीवः गाण्डी अस्य अस्ति विग्रहे गाण्डजगात्संज्ञायाम् इत्यनेन व प्रत्ययः भवति। गाण्डीव इति शब्दः तद्धितान्तः सिद्धः भवति। एतेषां सर्वेषां शब्दानामपि नपुंसकत्वमपि भवति पुल्लिङ्गत्वमपि भवति इति अत्र अर्थः अवगन्तव्यः। समीचीनम्। अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति अटवी स्त्रियाम् इति। तत्र अटवी इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। स्त्रियाम् इति सप्तम्यन्तं भवति। सप्तमीविभक्तेः एकवचनान्तं भवति। समीचीनं। लिङ्गम् इति अनुवर्तते। व्याख्याता कथयति अयं वनाभिधानः। अतएव तत्र सूत्रं पठितं खलु मुखनयन इत्यादिना क्लीवता प्राप्ता भवति, परन्तु एतेन स्त्रीलिङ्गम् एव स्त्रीलिङ्गतैव अत्र भवति इति भावः। सम्यक्। अटकतौ इति धातोः पद्यटिभ्यामपि इत्यनेन सूत्रेण अवि इति प्रत्ययः भवति। अटवि इति शब्दः सिद्धः भवति। कृतिकारादक्तिनः इत्यनेन ङीषि सति अटवी इति च अत्र शब्दः सिद्धः भवति। सम्यक्। अग्रे तु व्याख्याता सङ्ख्येति
सूत्रान्तरं प्रति गच्छति। वयम् अग्रे विद्यमानं सूत्रम् आदौ पठामः। अग्रे सूत्रं भवति लोपधः इति। लः उपधः यस्य सः लोपधः इति भवति। अत्र नपुंसके इति अनुवर्तते, लिङ्गम् इति च अनुवर्तते। सम्यक्। ततश्च सूत्रस्य अर्थः सरलः एव। लोपदः यः शब्दः सः नपुंसकलिङ्गे भवति इति। कूलं, कुलं कूलं स्थलम् इत्यस्ति। कुलसंस्थाने इति धातोः इगुपधज्ञापिरः प्रीकिरः कः इत्यनेन कप्रत्ययति कुलशब्दः सिद्धः भवति। कूल आवरणे इति धातोः पचाद्यचि सति कूलशब्दः सिद्धः भवति। स्थल आस्थाने इति धातोः पचाद्यचि सति स्थलशब्दः च सिद्धः भवति इति विशेषः। अत्र व्याख्याता न किमपि कथयन्नस्ति। अग्रिमं सूत्रं पठामः। तत्र अग्रे सूत्रं भवति तूलोपलतालकुसूलतरलकम्बलदेवलवृषलाः पुंसि। गतसूत्रस्य अपवादः अयं तूलः। एते शब्दाः लोपधाः सन्ति यदि तर्हि अपि एते पुल्लिङ्गे एव भवन्ति इति भावः। अयं तूलः। तूलनिष्कर्षे इति धातोः युगपदज्ञाप्रीग्रः कः इत्यनेन कप्रत्यये सति तूलशब्दः सिद्धः भवति। उपपूर्वकात् ला आदाने इति धातोः आतश्चोपसर्ग इत्यनेन कप्रत्यये सति उपलशब्दः सिद्धः भवति। ततः तलप्रतिष्ठायाम् इति धातोः पचाद्यचि सति ण्यन्तात् पश्चात् णेर्लोपः भवति। पचाद्यचि सति तालशब्दः णेर्लोपः न भवति वाति। तलप्रतिष्ठायाम् इत्यस्मात् णिच् भवति। णिजन्तात् अच् प्रत्ययः भवति। अनिडादौ आर्धधातुके एव खलु णेर्लोपः। अयं तु अत्र तु ईट् प्रसङ्गः नास्ति इति भावः। अस्तु, तालः एवं सिद्धः भवति। कुसूलशब्दः तु कुससंश्लेषणे इति धातोः खर्जि पिञ्जादिभ्यः ऊरोलच इति गुणादिसूत्रात् ऊलच प्रत्यये सति कुसूलशब्दः सिद्धः भवति। तरलः इति तरन्लात् इति विग्रहे सति तर उपपदे ला आदाने इति धातोः आतश्चोपसर्गे इत्यनेन कप्रत्यये सति तरलशब्दः सिद्धः भवति। ततः कम्बल इति कम्बगतौ इति धातोः वृषादिभ्यश्चित् इत्यनेन कलप्रत्यये सति कम्बल इति शब्दः सिद्धः भवति। देवलः इति च तत्र देवान् लाथि इति विग्रहे देव उपपदे ला आदाने इत्यनेन आतोनुपसर्गे कः इति सूत्रद्वारा कप्रत्यये देवलशब्दः सिद्धः भवति। वृषुसेचने इति धातोः वृषादिभ्यश्च इति औणादिके कलच प्रत्यये सति वृषल इति शब्दः च सिद्धः भवति इति एतत् सूत्रगतः विशेषः भवति। अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति शीलमूलमङ्गलसालकमलतल मुसलकुण्डलपललमृणालवालनिगलपलालविडाल शिलशूलाः पुंसि च इति भवति सूत्रं। शीलादीनाम् इतरेतरयोगद्वन्द्वः भवति शब्दानां। पुंसि इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। समीचीनं। लोपधः इति नपुंसके इति लिङ्गम् इति चानुवर्तते प्रकृते। सूत्रार्थः स्पष्टः। चात् क्लीबे पुल्लिङ्गे अपि एते शब्दाः भवन्ति, अपि च क्लीबे अपि एते शब्दाः भवन्ति। अतः मूले तु तत्र शीलं शील इति एवमेव उक्तमस्ति। शीलं शीलः नाम इदं शीलम् अयं शीलः इति उभयथापि अत्र प्रयोगाः द्रष्टव्याः इति भावः। सम्यक्। तर्हि शीलशब्दः शीलसमाधौ इति सूत्रद्वारा इति धातोः तत्र घञ् प्रत्यये सति सिद्धः भवति। मूलशब्दः मूलप्रतिष्ठायाम् इत्यस्मात् युगपदज्ञाप्रीग्रहः इत्यनेन प्रत्यये सिद्धः भवति। मङ्गल इति मगि सर्पणे इति धातोः मङ्गेरलच् इत्यनेन अलच् प्रत्यये सति शब्दः सिद्धः भवति। साल इति शलधातोः शोपदेशः अकर्तृचकारके संज्ञायाम् इत्यनेन घञ् प्रत्यये सति सिद्धः भवति। कम् अलति इति विग्रहे कम् क इति उपपदे अलभूषणादि इति धातोः मूलविभुजादिभ्यः कः इत्यनेन कप्रत्यये सति कमलशब्दः सिद्धः भवति। ततः तलप्रतिष्ठायाम् इति धातोः पचाद्यचि सति तल इति शब्दः सिद्धः भवति। मुसले इति मुस्यति अनेन इति
अर्थे मुसखण्डने इति धातोः वृषादिभ्यश्चित् इत्यनेन कर्प्रत्यये सति मधुरशब्दः सिद्धः भवति। पुनः कुडिरक्षायाम् इति धातोः वृषादिभ्यश्चित् इत्यनेन कर्प्रत्यये सति कुण्डल इति शब्दः सिद्धः भवति। ततः पलल इत्यत्र परगतौ इति धातोः वृषादिभ्यश्चित् इत्यनेन कलप्रत्यये सति पललशब्दः सिद्धः भवति। मृणाल इति मरणहिंसायाम् इति धातोः तिमिविषि इति धातोः कालं प्रत्यये सति शब्दः सिद्धः भवति। ततः वलसंवरणे इति धातोः पचाद्यचि सति नाम तत्र ण्यन्तात् पचाद्यचति वालशब्दः सिद्धः भवति। निगल इति निपूर्वकात् गल अदने इति धातोः पचाद्यचि सति शब्दः सिद्धः भवति। पलाल इति पलगतौ इति धातोः तमिविषि इत्यादि सूत्रद्वारा कालन् प्रत्यये कृते सति पलालशब्दः सिद्धः भवति। पुनः विडाल इति विडा आक्रोश इति धातोः तिमिवशि इत्यनेन कालन् प्रत्यये कृते सिद्धः शब्दः भवति। खिल इति खिल उञ्छे इति धातोः तत्र इवुदज्ञाप्रः कः प्रीग्रः कः इति सूत्रद्वारा कप्रत्यये सति खिलशब्दः सिद्धः भवति। शूलरुजायाम् इति धातोः इवुदज्ञाप्रीग्रः कः इत्यनेन कप्रत्यये सति अयञ्च शब्दः सिद्धः भवति इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। एवञ्च अस्मत्क्रमे लिङ्गानुशासनम् इत्याख्यस्य अस्य प्रकरणस्य अयम् अष्टमः पाठः सम्पन्नताङ्गतः। नपुंसकाधिकारप्रकरणस्य च अवान्तरः द्वितीयः पाठः एषः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।